हरे श्रीनिवास अधिकाञ्चिकेळिलोलै अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयम् अशमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणिता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्या मधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददाम्भचेता आनङ्गब्रह्मतत्त्वबोधिसिराम् ऐक्षिः पाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिश्रुद्धान्तम् अहितविलासभङ्गी आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तु लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भो वञ्चनवैदग्ध्यमूलमवलम्बे परिणतवतीं चतुर्था पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पिता पदशिल्पां तां नमामि कामाक्षीम् आदिक्षन्मम गुरुराडाधिक्षान्ताक्षरात्मिकां विद्यां स्वाधिष्ठचापदण्डां नेदिष्ठामेव कामपीठगताम् तुष्यामि हर्षितस्मरा शासनया काञ्चीपुरकृतासनया स्वासनया सकलजगत् भासनया कलितशम्बरासनया प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरां सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा केनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडध्वारण्यं दरलितकुसुम्भसम्भृतारुण्यं कलये तव तारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमाना मतुलां करवाणि पारणामक्षोः आनन्दपाकभेदा मरुणिमपरिणामगर्वपल्लवितां बाणशृणिपाशकार्मुका पाणिममुं कमपि कामपीठगतं
येणधरकोणचूडं शोणिमपरिपाकभेदमाकलये। किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी संबाधकरी तमसा मम्बाजागर्ति मनसि कामाक्षी। मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। रक्षोऽस्मि कामपीठी लालिकया घनकृपाम्बुकालिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया। लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे। मूर्तिमतिमुक्तिबीजे मूर्ध्निस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुदिशास्माकम्। वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं। पुरमथनपुण्यकोटी पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटी विहरतु करुणाविपाकपरिपाटी।